हिरण्याक्षे पौत्रि प्रवरवपुषा देव भवताः हते शोकक्रोधग्लपित धृतिः एतस्य सहजः हिरण्यप्रारम्भः कशिपुः अमराराति सदसि प्रतिज्ञां एतेन तव किल वधार्थं मधुरिपो विधातारं घोरं सखलु तपसि त्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनर मृगाद्देहि अनिधनं वरं लब्ध्वा तृप्तो जगदिह भवन् नायकम् इदं परिक्षुन्दन् इन्द्रात् अहरत दिवं त्वाम् अगणय निहन्तुं त्वां भूयः तव पदम् अवाप्तस्य चरिपोः बहिः दृष्टेः अन्तर्धरित हृदये सूक्ष्मवपुषा नाद उच्चैः तत्राप्यखिल भुवनान्ते च मृगया भियायातं मत्वा सखलु जितकाशी निववृते ततो अस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेः वीणापाणेः अधिगतभवत् भक्तिमहिमा स वै जात्या दैत्यः शिशुरपि समेत्य त्वयि रतिं गतः त्वद्भक्तानां वरद परमोदाहरणताम् सुरारीणां हास्यं तव चरणदास्यं निजसुतेः स दृष्ट्वा दुष्टात्मा गुरुभिः अशिशिक्षच्छिरम् अमुं गुरुप्रोक्तं च असौ इदम् अभद्राय दृढम् इति अपाकुर्वन् सर्वं तव चरणभक्तैव ववृधे अधीतेषु श्रेष्ठं किम् इति परिपृष्ठेत तनयेः भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिः अस्य इति अभिविदा वधोपायान् अस्मिन् व्यतनुत भवत्पादशरणे सशूलैः आविद्धः सुबहु मथितो दिग्गजगणैः महासर्पैः दष्टो अपि अनशन गराहारविधुतः गिरीन्द्रौ अक्षिप्तो अपि अहः परमात्मलय विभो त्वयि न्यस्तात्मत्वात् किमपि न निबीडाम् अभजत ततः शङ्काविष्टः स पुनः अतिदुष्टोऽस्य जनको गुरुक्तया तद्गेहे किल वरुणपाशैः तमरुणत् गुरोश्च असान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेः तत्त्वं परममपि विज्ञानम् अशिषत् पिता शृण्वन् बालप्रकरमखिलं त्वत्स्तुतिपरं रुषान्धः प्राह येनं कुलहतक कस्ते बलम् इति बलं मे वैकुण्ठः तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलम् इति धीरो अयम् अगादीत्
अरे क्वासौ सकलजगदात्मा हरिः इति प्रभिन्दे स्म स्तम्भं चलितकरवालोदितिसुतः अतः पश्चात् विष्णो न हि वदितुम् ईशो अस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम्। 25th दशकम्। स्तम्भे घट्टयतो हिरण्यकशिपोः कर्णो समाचूर्णयः आकुर्णज्जगदण्डकुण्डकुहरो घोरस्तवाभूद्रवः श्रुत्वा यं किल दैत्यराजहृदये पूर्वं गताभ्यश्रुतम् कम्पः कश्चन सम्पपातचरितो अपि अम्भोजभूर्विष्टरात् दैत्ये दिक्षु विशिष्टचक्षुषि महासंरम्भिणी स्तम्भतः सम्भूतं न मृगात्मकं न मनुजाकारं वपुः ते विभो किं भीषणम् एतत् अद्भुतम् इति व्यद्भ्रान्तचित्ते सुरे विस्फूर्जद्धवलोग्र रोमविकसद्वश्वा समाजृम्भताः तप्तस्वर्णसवर्ण घूर्णदतिरूक्षाक्षं सटाकेसरः प्रोत्कम्प प्रनुकुम्बिताम्बरमहो जीयात्तवेदं वपुः व्याप्त महाधरी सखमुखं खड्गोग्रवल्गमहा जिह्वा निर्गम दृश्यमानसुमहा दंष्ट्रायुघोट्टामरम् उत्सर्पद्वलिभङ्ग भीषणहनुं ह्रस्वस्थयीस्तरः ग्रीवं प्रीवर दोष्यतोद्गत नख क्रूरांशुदूरोल्बणम् व्यामोल्लङ्घि घनोपमघन प्रध्वान निर्धावित स्पर्धालुप्रकरं नमामि भवतः तन्नारसिंहं वपुः नूनं विष्णुः अयं निहम्यि अमुम् इति भ्राम्यत् गता भीषणं दैत्येन्द्रं समुपद्रवदम् अधृता दोर्भ्यां पृथुभ्याम् अमुम् वीरो निर्गलितो अथ खड्गफलके गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनः आपपादभुवनग्रासोद्यतं त्वाम् अहो भ्राम्यन्तं दिति च अधमं पुनरपि प्रोद्गृह्य दोर्भ्यां जवात् द्वारे अथोर्युगे निपात्य नखरान् व्युत्खाय वक्षो भुवि निर्भिन्दन् आदिगर्भ निर्भरगलत् रक्ताम्बु बद्धोत्सवम् पायम् उदैरयो बहुजगत् संहारि सिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तोन्नमद्वश्मणिः प्रत्युत्पत्य समस्तदैत्यपटरीं च आकाद्यमाने त्वयि भ्राम्यद् भूमि विकम्पिताम्बुधिकुलं व्यालोलशैलोत्करं प्रोत्सर्पत्खचरं चराचरम् अहो दुस्ताम् अवस्थां दधौ तावन् मांसवपाकराळवपुषं घोरान्त्रमालाधरं त्वां मध्ये सभम् इद्धरोषमुषितं दुर्वारगुर्वारवम् अभ्येतुं न शशाक कोऽपि भुवने
दूरे स्थिता भीरवः सर्वं शर्व विरिञ्च वासवमुखाः प्रत्येकम् अस्तोषत भूयो अपि अक्षत रोषधाम्नि भवति ब्रह्माज्ञया बालकेः प्रह्लादे पदयोः नमति अपभये कारुण्यभाराकुलः शान्तस्त्वं करम् अस्य मूर्ध्नि समधाः स्तोत्रैः अथोद्गायतः तस्य अकामधियो अपि तेनिथ वरं लोकाय चानुग्रहम् एवं नाटित रौद्रचेष्टित विभोः श्रीतापनीयाभिध श्रुत्यन्त स्फुटगीत सर्वमहिमन् अत्यन्त शुद्धाकृते तत्तादृग् निखिलोत्तरं पुनरहो कस्त्वं परोल्लङ्घयेत् प्रह्लादप्रिय हे मरुत्पुरपदे सर्वामयात् पाहि माम् हिरण्याक्षे पौत्रि प्रवरवपुषा देव भवताः हते शोकक्रोध